नमो नमः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। यद्विद्याविलासेन भूतभौतिकसृष्टया नौमितं परमात्मानं सच्चिदानन्दविग्रहम्। सर्वेभ्यो नमस्कारः। अद्य हम श्रीमद्भगवद्गीतायां कर्मयोगः इति विषयम् अधिकृत्य किञ्चित् वक्ष्यामि। यद्यपि अहं प्रामाणिक वक्ता नास्मि, तथापि स्वबुद्धौ स्वमतया यत् गुरुजनैः साकं यत् शास्त्रे यत् अधीतम् अस्ति तद् स्वबुद्ध्यानुसारम् अहं वक्ष्यामि कर्मयोगविषये। तो सर्वे जानन्ति एव, ब्रह्मपुराणानुसारं मार्गशीर्षमासस्य एकादश्यां तिथौ भगवान् श्रीकृष्णेन अर्जुनं यदुपदेशं प्रदत्तं तद् एतस्मिन्नेव दिवसे प्रदत्तम्। अतः तस्मादेव एतस्मिन् दिवसः गीता जयन्ती इति महोत्सवनाम्ना जनाः आमनन्ति। गीता पठनपाठनेन मननेन चिन्तनेन मानवजीवने श्रेष्ठतायाः भावाः आगच्छन्ति। गीता मात्र रक्तवस्त्रेषु वेष्टित्वा गृहे स्थापनाय न वर्तते, अपितु गीता अध्ययनपुरस्सरं तस्मिन् ये सन्देशाः ये उपदेशाः सन्ति तेषाम् आत्मसात्करणाय वर्तते। गीतायाः सन्देशम् उपदेशम् अस्ति न च दैन्यं न च पलायनम्। गीता पुरुषार्थं प्रति उपदिशति। श्रीमद्भगवद्गीतायाम् अर्जुन द्वारा प्रष्टव्या ये प्रश्नानि सन्ति, यथा कर्तव्याकर्तव्य विषये, धर्माधर्म विषये, स्वार्थपरार्थयोर्विषये, स्वकीयं परकीयम् इति विषये, आत्मनः नित्यतायाः विषये, जीवनस्य विषये, एतत् सर्वेषां प्रश्नानां समाधानं गीतायां वर्तते। स्वकीयं परकीयं कर्तव्यम् अकर्तव्यं धर्माधर्म आदिषु आदिद्वन्द्वेषु संलिप्तः अर्जुनः, तस्मै अर्जुनाय भगवान् श्रीकृष्णः कर्ममार्गस्य उचित उपदेशः ददति। निवर्तमानकाले अपि महात्मा गान्धी, लोकमान्य तिलक, विनोबा भावे, स्वामी विवेकानंद सदृशः महात्मनः अपि श्रीमद्भगवद्गीतायाः उपदेशान् आत्मसात् कुर्वन्ति स्म। महात्मा गान्धी तु कथयति यत् गीता अस्माकं हृदयेषु विद्यमाना ये द्वन्द्वाः सन्ति तेषां वर्णनम् अस्ति। यदा मह्यं
महात्मा गान्धी कथयति, यदा मह्यं कोऽपि सन्देहो भवति, यदा अहं दुःखी भवामि, तदा अहं गीताशरणं गच्छामि। तदनन्तरं घोरविषादे अपि अहं शान्तिम् आप्नोमि। श्रीमद्भगवद्गीतायाम् अर्जुनः मधुसूदनेन प्रश्नं पृच्छति, किम् अध्यात्मम्? भगवानः कथयति, स्वभावो अध्यात्मोच्यते। स्वस्वरूपम् अर्थात जीवात्मा एव अध्यात्म नाम्ना कथ्यते। जीवात्मनः तात्पर्यम् आत्मनः तादृशरूपेण वर्तते या त्रिगुणात्मिका प्रकृतेः तत्त्वानां संघातेन निर्मित शरीरस्थ प्रकृतेः गुणैः सम्मुह्य पौनः पुण्येन शरीररूपे जन्म मृत्युम् आप्नोति। भारतीय चिन्तनस्य प्राणभूता वैदिक संस्कृतेः सारभूता गीतायाः महता वागातीत अस्ति। गीता सुगीता कर्तव्या किमन्य शास्त्र विस्तरैः, यः स्वयं पद्मनाभस्य मुख पद्म कमलात् विनिश्रिता। अथ च सर्ववेदमयी गीता, सर्वोपनिषदो गावो दुग्धा गोपालनंदन इत्यादि इत्यादि। गीता यथार्थतः एतादृशः धर्मग्रन्थोऽस्ति यस्मिन् सर्वे सम्प्रदायानां समन्वयात्मकं समावेशः भवति। एतस्मिन् ग्रन्थे धर्म दर्शन नीतेः त्रिवेणी वर्तते। एतस्य चिन्तनं व्यापकं वर्तते, सार्वभौमिकं वर्तते, सार्वकालिकं वर्तते, सत्यस्य सहकारी ग्रन्थोऽयं वर्तते। आत्मज्ञानस्य गूढरहस्यानां परिचायको ग्रन्थोऽयम् अस्ति। एतस्य ग्रन्थस्य अध्ययनेन मननेन च मानव मनः परिष्कृतो भवति, अंतर्मुखी च भवति। श्रीमद्भगवद्गीतायाः प्रारम्भः धर्मशब्देन तथा परिसमाप्ति मम शब्देन भवति। धर्मशब्दस्य अर्थः चेत् कर्तव्यं भवति, करणीयं वा। तत्र मम धर्मः अर्थात मम कर्तव्यं किमस्ति? मम धर्म एतयोः शब्दयोः एव सम्पूर्णा गीता सम्पुटिता वर्तते। मम धर्मः। धनुर्धर अर्जुनाय भगवान् कर्तव्य विषये मम धर्म मम कर्तव्य इति विषये उपदेशं प्रददति। तदेव गीता, सा एव गीता। एका विलक्षण विशिष्ट परिस्थितौ श्रीकृष्णः गीतायाः उपदेशं ददाति। कुत्र ददाति? समराङ्गणे। तत्तु भगवान् श्रीकृष्णः एव कर्तुं शक्नोति। अन्येषां युद्धक्षेत्रे तु कोऽपि ध्यानस्य, कर्मस्य, योगस्य, भक्तेः उपदेशं कर्तुं न शक्नोति। तत्तु भगवान् श्रीकृष्णः एव कर्तुं शक्नोति। स्यात् महात्मा गान्धिना अपि पूर्वम् एकम् उद्घोषं कृतं, कर्मैव पूजा, वर्क इज वर्कशिप। जनाः किं कुर्वन्ति? यत् किमपि प्रतिदिने कुर्वन्ति तदेव कर्म और तदेव पूजा। यत्किमपि कर्माणि कुर्वन्ति जनाः तदेव पूजा एवं कथयन्ति। अहम् अन्यं किमपि न करोमि, तीर्थयात्रां न करोमि, पूजा इत्यादि न करोमि, अहं तु कर्माणि करोमि, तदेव पूजा। परं च अत्र इदं ध्यातव्यं यत् मानवः ये कर्माणि कुर्वन्ति प्रतिदिने, तत्
किं पूजा अस्ति? यतोहि कश्चन प्रातःकाले उत्थाय नित्यनैमित्तिकादिक्रियां करोति, स्नानादि करोति, अल्पाहारं करोति, तथा कार्यालये गन्तुं सः स्वकीयां पत्न्यां कथयति, मम उपानहौ कुत्र वर्तते, वस्त्राणि कुत्र वर्तन्ते, झटिति आनयतु, भवतां कृते आजीविकाम् अहं करोमि, भवतां कृते कार्यालये गच्छामि, भवतां पालनपोषणस्य दायित्वं मम उपरि अस्ति, भवान् न जानाति, भवती न जानाति, इत्यादि इत्यादि। तदनन्तरं सः कार्यालये गच्छति, वाहनेन मार्गः सर्वत्र अद्यतनीयदिवसेषु अवरुद्धो भवति एव, तत्र मार्गे कोलाहलं भवति, कुत्रचित् केशाकेशी मुष्टामुष्टि अपि भवति, तथैव सः विलम्बेन कदाचित् समयानुसारं कार्यालये गच्छति, तत्र सम्पूर्णे दिवसे कार्यं करोति खिन्नमनसा, तत्रापि बहुविधाः समस्याः भवन्ति एव। ततः सायं पुनः आगच्छति गृहं, तथैव मार्गेण गृहे आगत्य पुनः जलम् आनयतु, एवं करोतु, एवं करोतु। तो पत्न्यां पुनः कथयति, भवतां कृते आजीविकाम् अहं करोमि। परं च किमिदम्, एतत् किं कर्म अस्ति? एतत्तु कर्मयोगः न भवितुं शक्नोति। एतत्तु कर्तव्यम् अस्ति, एतत्तु करणीयमेव, एतत्तु कर्तव्यम् अस्ति। कर्मयोगः कदा भविष्यति तर्हि? कर्मयोगः तदैव भविष्यति यदा मानवः अनासक्तभावेन फलाकाङ्क्षारहितम् ईश्वर अर्पणबुद्ध्या कर्माणि कुर्वन्ति चेत् मानवाः, तदेव कर्मयोगो भवति। मामानुस्मर युद्धस्व च, भगवान् श्रीकृष्णः कथयति। अतः ये तु प्रतिदिने जनाः कुर्वन्ति तत्तु सामान्यकर्माणि, यतोहि कर्ताभावेन ये कर्माणि कुर्वन्ति तस्य भोक्ता अपि ते एव भविष्यन्ति इति तु निश्चयं वर्तते। यतोहि एतादृशानि कर्माणि तु पशुपक्षिणः अपि कुर्वन्ति। यथा श्रीमद् दुर्गासप्तशत्यां प्रथम उत्तमचरित्रे तत्र मेधा ऋषि वैश्यसूत प्रसंगे तत्र प्रथम चरित्रे एव आगच्छति। कर्णमोक्षादितान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रा साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय ननु एतान् किं न पश्यसि। कर्णमोक्षादितान् मोहात् पीड्यमानानपि क्षुधा। तो एतादृशः तु कर्मयोगः न भवति। एवं तु कर्मयोगः न भवति। कर्मयोगः तु तदा एव भविष्यति यदा ईश्वर अर्पण बुद्ध्या ईश्वरं स्मर्य भावेन चेत् मानवः कर्माणि कुर्वन्ति, तदेव कर्मयोगः भविष्यति। यतोहि कुत्रचित् भाष्यकविना लिखितमस्ति यत् ये विद्वांसः सन्ति अथवा ये कर्मयोगिनः सन्ति अथवा सामान्यजनाः सन्ति, तेषां शरीरं तु सामान्यमेव, सदृशमेव, परं च तत्र बुद्धौ भेदः भवति। सामान्यजनाः तु कर्माणि कुर्वन्ति, परं च ये विद्वांसः कर्मयोगिनः सन्ति ते ईश्वर अर्पणबुद्धया कर्तृशून्यबुद्धया अहं कर्ता नास्मि, ईश्वरः कारयति, ईश्वरार्पणं बुद्ध्या अनासक्तभावेन ते कर्माणि कुर्वन्ति। प्राज्ञस्य मूर्खस्य च कार्ययोगे समत्वम् अभ्येति तनुः न बुद्धिः इति कुत्रचित् कविभाष्येनपि उक्तमस्ति। सूक्ष्मदृष्ट्या विचारं भवति चेत् गीतायाः मुख्यप्रतिपाद्यविषयः कर्मयोग एव अस्ति। यतोहि गीतायाः उदयः किमर्थं कथं च भवति,
यदा एतस्य प्रश्नस्य उत्तरम् अवलोकयामः तदा पाण्डवसेनायाः नायकः अर्जुनः युद्धभूमौ उभयोर्सैन्योर्मध्ये स्थितं वर्तते। कथं स्थितं वर्तते? तत्र सेनायां किं पश्यति? समक्षेमं सम्बन्धिनः सन्ति, आचार्याः सन्ति, गुरून्, पितामहः, पुत्राः, पौत्राः, सुहृदाः, श्यालाः, मातुलाः, एते सर्वे सम्बन्धिनः सम्मुखे सन्ति। योद्धुं ते उपस्थिताः सन्ति, समवेताः सन्ति। तो एतद् दृष्ट्वा एवं दृष्ट्वा सा विभिन्नवार्तां करोति भगवान् श्रीकृष्णेन सह। तो कंपतीव अंगानि वेपुतश्च शरीरे रोमहर्षश्च जायते। अन्यत् किं कथयति यत् गाण्डिवं संसरस्ते हस्तात् त्वच्चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः। अर्थात भ्रमित मनसा सह अर्जुनः तत्र अस्ति। अहं युद्धं न करिष्यामि न युत्सय इति उक्त्वा सः स्यन्दनस्य पृष्ठभागे तूष्णीं बभूव। तस्मिन्नेव काले भगवान् श्रीकृष्णः तस्मै तस्य तादृश अवस्थाम् अवलोक्य तस्मै उपदेशं प्रददति। तद् उपदेशम् एव कर्मयोगः। भगवान् श्रीकृष्णः सर्वप्रथमं किं कथयति? क्लैब्यम् आस्मगमा पार्थ नैतत्त्वयि उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप इत्यादि इत्यादि। यदृच्छयाचोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम् हतो वा प्राप्स्यति स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय इत्यादि इत्यादि। अग्रे भगवान् श्रीकृष्ण आसक्तिरहितं निरपेक्षं भूत्वा कर्म कर्तुं प्रेरयन्ति। कर्मयोगस्य अधिकारसूत्रम् अस्ति। एकमेव अधिकारसूत्रं कर्मण्येव अधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूं ते संगोऽस्तु कर्मणि। अत्र किमस्ति? श्रीकृष्ण कथयति कि मानवस्य कर्मणि एव अधिकारः अस्ति, फलेषु नास्ति। मानवः कर्म कर्तुं तु स्वतन्त्रः अस्ति, कर्म करणे तु स्वतन्त्रम् अस्ति, फले नास्ति। यतोहि कर्म तु एक व्यक्तेः करोति, कर्म तु व्यष्टिः करोति, फलं समष्टेः भवति, फलं तु समष्टिः ददाति। कर्म करणस्य तु अधिकारं वर्तते, फलानयनस्य सामर्थ्यं मनुष्यस्य नास्ति। कर्म करणस्य सामर्थ्यम् अस्ति। कर्म इदानीं भवति, सम्प्रति भवति, वर्तमाने भवति, फलं तु भविष्ये वयं भवामः न भवामः कोऽपि न जानन्ति। तथा च ये जनाः फलाकाङ्क्षां कुर्वन्ति ते तादृशं कर्माणि न कुर्वन्ति। यतोहि तेषां चित्तः, तेषां मनः फला आकाङ्क्षा एव पूरितं भवति। ते कर्महीना भवन्ति प्रायः। ये अत्यधिक फले आसक्ताः भवन्ति जनः एवं चिन्तयति, अहो अद्य रात्रौ एव अहं कोट्याधिपति भवामः। यथा शेख चिल्ली तस्य कल्पनाः आसन् तथैव। तो येषां जनानां फलेषु आसक्ति वर्तन्ते ते कर्महीनाः प्रायः भवन्ति। यतोहि तेषां जनानां सम्पूर्णाशक्ति फले एव व्ययः भवति।
और ये जनाः कर्माणि कुर्वन्ति फलं त्यक्त्वा कर्ता अभावेन तेषां सम्पूर्णा मानसिकशक्ति कर्मणि एव लगति, फलचिन्तनाय अवसरः एव नास्ति, तेषां फलम् अपि शीघ्रमेव भवति। मानव ईश्वरयोः मध्ये एका सीमा रेखा, एका परिधि वर्तते। ये कर्माणि मानवाः कुर्वन्ति, ये कर्तुं शक्नुवन्ति, तानि कर्माणि ईश्वरः कदापि न करोति। तथा यानि कर्माणि ईश्वरः करोति तानि मानवः कर्तुं न शक्नोति। अतः एका सीमा रेखा मध्ये वर्तते। यथा कश्चन मानवः स्वकीयक्षेत्रे बीजं वपति, खाद्यादिकं ददाति, मृत्तिका जलं ददाति, समतलं करोति, रक्षणं करोति पशुपक्षिभ्यो। एतत्तु मानवस्य कर्म। परं च तस्मिन् बीजे अंकुरोत्पादनं, फलोत्पादनं, पत्रपुष्पादि उत्पादनं मानवः न कर्तुं शक्नोति। फलोत्पादनक्षमता मानवे नास्ति। मानवस्य स्वकीयसीमा वर्तते कर्म कर्तुमपि। यतोहि मानवः ऋतुपरिवर्तनं कर्तुं न शक्नोति, वृष्टिः स न कर्तुं शक्नोति। यथा ईश्वरः सस्यादीनां भोजनादीनां व्यवस्थां करोति, परं च भोजनस्य अन्नस्य पाचनं तु मानवः एव करोति। ईश्वरः पक्त्वा न दास्यति। या ईश्वरः भोजनं भवतां सम्मुखे अस्ति, तो भवान् एव भोजनं करोति, मुखे तु ग्रासं न दास्यति ईश्वरः। अतः कथनस्य तात्पर्यम् इदम् अस्ति यत् मानवोचित कर्माणि मानवः एव कुर्यात्, ईश्वरस्य कर्माणि ईश्वरः करोति। एवमेव किं भवति, बहुविधः एतादृशाः अपि जनाः सन्ति ये कर्तृत्वभावं विना किमपि कर्तुं न शक्नुवन्ति। कर्तृत्वभावं ते इच्छति एव, तेषां कृते अपि कर्मयोगः। ये शान्तिं नाप्नुवन्ति, यत् अहमेव कर्ता अस्मि, अन्यः किम्, आसक्तिभावेन ये कर्माणि कुर्वन्ति अथवा ये कर्तृत्वभावेन कर्माणि कुर्वन्ति, तेषां कृते अपि कर्मयोगः। यतोहि श्रीमद्भगवद्गीता शास्त्राणि द्विविध्यं तत्र शास्त्राणां वर्तते, प्रवृत्तिमार्ग, निवृत्तिमार्ग। यथा श्रीमद्भगवद्गीता प्रायशः प्रवृत्तिमार्गस्य ग्रन्थो एव अस्ति। यतोहि भगवान् श्रीकृष्णः अर्जुनं कथयति यत् युद्धस्व मामानुशमर युद्धस्व च। तो अत्र यथा भगवान् श्रीकृष्णः कथयति यत् इदं गुह्यतमं योगं पूर्वं प्रोक्तं मया सूर्यः प्रोक्तं विवस्वतः स्वपुत्र इक्ष्वाकु, तेन क्रमेण राजऋषयो विदुः। अत्र विचारणीयमस्ति यत् ये प्रवृत्तिमार्गे सन्ति, तेषां कृते एषः उपदेशः। ये निवृत्तिमार्गे ब्रह्म, यथा नारदः, सनत्कुमारः, दत्तात्रेयः, एते तु निवृत्तिमार्गे। अत्र पुनः किम् उक्तं, पुनः राजऋषयो विदुः, न तु ब्रह्मऋषयो। अतः प्रवृत्तिमार्गः ग्रन्थो अस्ति। अत्र इदमपि विचारणीयमस्ति यत् योगः तु एकविधम् एव भवति। योगस्य प्रकाराः न भवन्ति, यथा भक्तियोग, हठयोग, प्राणायाम, अष्टाङ्गयोग, कर्मयोग, ज्ञानयोग। योगः तु एकविधमेव, मनसः आत्मनि स्थापनं योगः। किं भवति, यस्य यादृशी मनोस्थितिः वर्तते, यथा
कश्चन कर्मयुक्तः कश्चित् कर्म करोति कर्मणि एव रतः भवति यस्य मनः कर्मणि लगति तस्य कृते कर्मयोगः यः ज्ञानं प्रति आकृष्टं भवति तस्य कृते ज्ञानयोगः भक्तिं प्रति भक्तियोगः इत्यादि इत्यादि। योगः तु एकविधम् एव। यथा यदा अर्जुनः दुःखी अस्ति प्रथमे अध्याये रोदति तो प्रथम अध्यायस्य नाम विषादयोगः। तत्र किमस्ति यत् येषां संस्काराः एतादृशाः सन्ति यत् कर्म तु करणीयमेव कर्म विना ते स्थातुं न शक्नुवन्ति कर्म करणं विना शान्तिं नास्ति तत्र इदं ध्यातव्यं यत् कर्म समये एतत् स्मरणीयं यत् अहं कर्ता नास्मि अनासक्तभावेन ईश्वरार्पणबुद्ध्या चेत् कर्म करोति तदा कर्मयोगः एव भवति। कुत्रचित् महाभारते लिखितमस्ति कर्मणा बध्यते जन्तु विद्या च प्रमुच्यते तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः। इदं विपरीतं श्लोकः अस्ति। यतः कर्मणा बध्यते जन्तु इत्यत्र बध्यते कर्मणा किमर्थं कर्मं कुर्यात् परं च अत्र एतद् ध्यातव्यं यत् कर्म स्वयमेव तु अचेतनम् अस्ति जड अस्ति स कस्मै स कथं अन्यान् बाधयितुं शक्नोति जडः तु किमपि न करोति कर्म अपि जडः अस्ति परं च अत्र कोऽपि विरोधो नास्ति अपि तु अत्र इदमेव ध्यातव्यं यत्र यत् फलाकांक्षा एव बध्नाति कर्म फलाकांक्षया आसक्तिभावेन एव मनुष्यः बध्यते अनासक्तिभावेन मुच्यते। अतः यतोहि ये निरपेक्ष भावेन कर्माणि कुर्वन्ति ईश्वर अर्पण बुद्ध्या कर्माणि कुर्वन्ति अनासक्त भावेन कर्माणि कुर्वन्ति कर्मयोगः एव भवति यतोहि तस्य फलं न भवति। यदा कर्ता भावेन कश्चन कर्माणि करोति तो भोक्ता भावेन भोक्तव्यम्। उपनिषत्सु अपि कथितम् अस्ति न हि अभुक्तं क्षीयते कर्म कल्पकोटिशतैरपि यो भक्ति यादृशं बीजं स लभते तादृशं फलम्। अतः भगवान् श्रीकृष्ण अर्जुनं कथयति किं कथयति नियतं कुरु कर्म त्वं कर्मज्यायो हि कर्मणा श्रीर्यात्रापि च तेन न प्रसिद्धेति अकर्मणा। कर्म तु आवश्यकम् अस्ति यतोहि बिना भी कर्मणा शरीरस्य यात्रा अपि न चलति। शरीरम् एव नष्टं भविष्यति चेत् मानवः कर्मं न कुर्यात्। उपनिषत्सु अपि मानवः कर्माणि कुर्युः इति आदेशं वर्तते। तत्रिषोपनिषदि कुर्वन्निः कर्माणि जिजीविषेत शतं समा एवं तो नान्यथेत्वस्ति न कर्मणि लिप्यते नरः। मानवः स्वप्रवृत्तेः अनुसरणं करोति। तत्र तुलसीदास रामचरितमानसे तुलसीदासेन लिखितमस्ति कर्म प्रधान विश्व करि राखा जो जश करहि सो तस फल चाखा। तो एतत्तु अनुभवजनित सत्यमस्ति यत् मानव प्रकृतिः सत्कर्म दुष्कर्माभ्यां मिश्रितो वर्तते। मानव मात्रस्य संपूर्ण जीवनं प्रलोभनस्य विरुद्धं अशुभस्य च विरुद्धं निरन्तर युद्धं वर्तते। गीता समये अपि कर्म विषयक समस्याः आसन्। मतमतान्तरेषु विभक्ताः आसन्। कुत्रचित् मीमांसायाः कर्मकाण्डं विजयघोषं करोति स्म कुत्रचित् बौद्धानाम् अभिनवविचाराः। मीमांसा दृष्टौ
तु निरर्थक ज्ञान कांडस्य अपेक्षया सार्थक कर्म कांडम एव श्रेयस्करम अस्ति। तत्र सूत्रमस्ति आम्नायस्य क्रियार्थत्वात् अनर्थक्यम अतदर्थानाम। स्व अज्ञान एवं मिथ्याभिमानत्वात् मानवः स्वं कस्यापि कर्मस्य कर्ता स्वीकरोति। श्रीमद्भगवद्गीतायाम् एतस्य विपरीतम् अपि श्लोकाः सन्ति। यथा जनाः कथयन्ति, अथवा तत्र श्लोकं वर्तते, ईश्वरः सर्वभूतानां हृदयदेशे अर्जुन तिष्ठति, भ्राम्यन् सर्वभूतानि यन्त्रारूढानि मायया। ईश्वरः सर्वप्राणिनां हृदये अस्ति एव, तथा च स्वमायया यन्त्रवत् जनान् भ्रामयति। अन्यतपि अस्ति, प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। यतो हि सर्वे प्राणिनः स्वस्वभाववशात् कर्मणि रताः सन्ति। किमपि निरोधः तत्र किं निरोधः कर्तुं शक्नोति। परं च एतादृशानां वाक्यानां तत्र किं प्रयोजनं, किं तात्पर्यम् अस्ति। यतो हि एतस्य अर्थं तु इदमेव अस्ति यत् मनुष्यः कर्मकरणे परतन्त्रो अस्ति। परं च एतत् भवितुं न शक्नोति, यतो हि व्यवस्था तु स्वतन्त्रस्य कृते अस्ति, परतन्त्रस्य कृते तु व्यवस्था नास्ति। चेत् मानवः परतन्त्रो अस्ति तो सफलभोक्ता अपि न भविष्यति। यदि स कर्म एव न करोति तो फलस्य भोक्ता कथं भविष्यति। फलभोक्ता तु स न भविष्यति चेत् परतन्त्रः अस्ति। अतः अत्र इदम् एव ध्यातव्यं यत् मानव एवं ईश्वरयोर्मध्ये मानवः एक सीमापर्यन्तं कर्मकरणे स्वतन्त्रो अस्ति। स सर्वं कर्तुं न शक्नोति। मनुष्यः कर्म कर्तुं कुत्र पर्यन्तं स्वतन्त्रो अस्ति। स्वतन्त्रतायाः सीमा परिधि कुत्र पर्यन्तम् अस्ति। यतो हि मनुष्यः कर्तुम् अकर्तुम् अन्यथा कर्तुं तु स्वतन्त्रो नास्ति।